ॐ आवाहनं न जानामि नैव जानामि पूजनं विसर्जनं न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ॐ यज्ञेन यज्ञम् अयजन्त देवाः तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ मन्त्रपुष्पाञ्जलिं समर्पयामि। ॐ गच्छ गच्छ सुरश्रेष्ठ स्वस्थाने परमेश्वर यत्र ब्रह्मादयो देवाः तत्र गच्छ हुताशन यान्तु देवगणाः सर्वे पूजामादाय मामकिम् इष्टकामसमृद्ध्यर्थं पुनरागमनाय च।